ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्मविद्याचार्याय नचिकेतसे च। पंचम मंत्रतः एकवारं पारायणं कुर्मः। अविद्यायामन्तरे वर्तमानाः स्वयं धीराः पण्डितं मन्यमानाः रम्यमाणाः पर्यन्ति मूढा अन्धेनैव नीयमाना यथान्धाः न साम्परायः प्रतिभाति बालम् प्रमाद्यन्तं वित्तमोहेन मूढम् अयं लोको नास्ति पर इति मानी पुनः पुनर्वशमापद्यते मे श्रवणायापि बहुभिर्यो न लभ्यः शृण्वन्तोऽपि बहवो यं न विद्युः आश्चर्यो वक्ता कुशलोऽस्य लब्धा
आश्चर्यो ज्ञाता कुशलानुशिष्टः आश्चर्यो समला मंत्रस्य शब्दशः अर्थं वयं गतपर्याये दृष्टवन्तः स्म। भाष्यं पश्यामः। मंत्रस्य प्रथमशब्दः अस्ति श्रवणाय, तदेव प्रतीकमस्ति। ततः भाष्यस्य आरम्भः। श्रवणायापि श्रवणायापि श्रवणार्थं श्रोतुमपि श्रोतुमपि यो न लभ्य आत्मा बहुभिरनेकैः यो न लभ्येरनेकैः शृण्वन्तोऽपि शृण्वन्तोऽपि बहवः अनेके अन्ये अनेके यम् आत्मानं न विद्युः न विदन्ति यम् आत्मानं विद्यते अभागिनः असंस्कृतात्मानः न विजानीयुः किं च अस्य वक्ता अपि आश्चर्यः अद्भुतवत् एव अनेकेषु कश्चिदेव भवति। तथा श्रुत्वा अपि अस्य आत्मनः कुशलः निपुणः एव अनेकेषु लब्धा कश्चिदेव भवति। यस्मात् आश्चर्यो ज्ञाता कश्चिदेव कुशलानुशिष्टः कुशलेन निपुणेन आचार्येण अनुशिष्टः सन् आरंभे संगतौ एव भगवान् शंकराचार्यः उक्तवान् यस्तु श्रेयसः अर्थी श्रेयोर्थी सः सहस्रेषु कश्चिदेव आत्मविद् भवति। तद्विधः अर्थात सर्वम् एतावता बहुविधं प्रलोभनम् एतत् सर्वं कृत्वा अपि भवतः मनसि संसार विषये जगत् विषये स्वर्गादिकं किमपि प्राप्तुम् इच्छा नाभूत्। अतः त्वादृक् एव कश्चित् तादृशः भवति यः एवं स्वर्गादिलोक सुख वैभवं त्यक्त्वा अपि केवलम् आत्मज्ञानमेव इच्छति। सः एव वस्तुतः श्रेयोर्थी अस्ति, श्रेयसः अर्थी अस्ति। अर्थात मोक्ष पुरुषार्थी सः एव भवितुमर्हति, नान्यः कश्चित्। एतादृशः तु दुर्लभः अलभ्यः। कथं? सहस्रेषु कश्चिदेव एवं एकं तु यथा पूर्वम् उक्तं भगवता श्रीकृष्णेन भगवद्गीतायामपि यथा उक्तं मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन् मां वेत्ति तत्त्वतः। अर्थात मनुष्याणां सहस्रेषु सहस्रं मनुष्याः मात्रं न, मनुष्याणां बहूनां तेषु
सहस्रेषु सहस्रम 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 इति कृत्वा बहुसहस्रेषु तादृशः तादृशेषु कश्चन एकः कश्चित् मनुष्याणां सहस्रेषु कश्चित् सिद्धये यतति सिद्धि निमित्तम आत्मज्ञान निमित्तम यतति प्रयतते प्रयत्नं करोति प्रयत्नं कुर्वन्तः अपि कियन्तः सन्ति बहवः तेषु बहुषु कश्चित् मां तत्त्वतः वेति यथार्थतया माम् अवगच्छति इत्युक्ते चैतन्यं ब्रह्म परमात्मानम् अवगच्छति इत्यर्थः एवं कथनस्य तात्पर्यं किमस्ति एषः विषयः तादृशः अस्ति एतं विषयम् अर्थात् आत्मज्ञानं प्राप्तुं स्वाभाविकतया जनानां प्रवृत्तिः न भवति यथा अस्माभिः पूर्वं चर्चितं तद्विषये जनाः केवलं सुखं सांसारिक विषयेषु पदार्थेषु सुखम इति पश्यन्ति वस्तुतः तत्र न सुखम सुखाभासः अस्ति तत्र सुखम अस्ति इति प्रतीयते अतः स्वाभाविकतया जनानां गतिः कुत्र भवति वैभवेषु सांसारिक सुखेषु केचन विद्वांसः सन्ति ये स्वर्गादि विषये किमपि श्रुतवन्तः तर्हि तत्प्राप्तुं प्रयतन्ते तेषां सा एव गतिः इति एवं कश्चन एव तादृशः भवति यः आत्मज्ञानमिच्छति परमपुरुषार्थमिच्छति अतः त्वादृष्टद्विधः तादृशः कश्चन एव तथा यस्मात् एवमस्ति तस्मात् या एतादृशः भवान् अस्ति तस्मात् भवादृशः एव कश्चन आत्मज्ञानं प्राप्तुं शक्नोति परन्तु भवान् अपि सुदुर्लभः मर्त्यलोके कति मनुष्याः कति विद्वांसः कर्मिणः उपासकाः कर्मोपास्तिनः कति सन्ति तेषु बालः एकः भवान् एतावत् पर्यन्तम् आगत्य मम पुरतः सर्वमपि प्राप्तुं शक्यते तत्सर्वं त्यक्त्वा आत्मज्ञानम् इच्छति अर्थात यथा तादृशः भवादृशः त्वादृशः कश्चन दुर्लभः तथैव आत्मज्ञानस्य प्रदाता मादृशः अपि सुदुर्लभः एव अस्ति एतदात्मज्ञानं श्रोतुम् अपि न लभ्यते अर्थात कः श्रावयिष्यति तादृशः वक्ता अपि न भवति सुदुर्लभः अस्ति किमर्थं तद्विषये स्वयमेव अत्र एतस्मिन् मन्त्रे उच्यते एकैकं शब्दं दृष्ट्वा पश्यन्तः भवामः यस्मात् श्रवणाय अपि अर्थात श्रवणार्थम श्रोतुं श्रवण निमित्तम अर्थात श्रोतुमपि यः न लभ्यः एतद् यत् आत्मज्ञानमस्ति एतदात्मज्ञानं श्रोतुम् अपि बहु विरलतया कश्चन लभ्यते वयम् अवगन्तुं शक्नुमः कति जनानां पञ्जीयनमासीत् स्मरामः कति जनाः इदानीं पर्यन्तमपि सन्ति तेषु कति जनाः प्राथमिकतया एतत् स्वस्य सीरियल् मध्ये स्थापयन्ति इत्युक्ते यस्मिन् दिने उपनिषद कक्षा अस्ति वेदांत कक्षा अस्ति तस्मिन् दिने तस्मिन् समये अहम् अन्यत्र कुत्रापि व्यस्तः एंगेज न भविष्यामि इति चिन्तनं येषां तेषां कृते वेदांत श्रवणं प्राथमिकतायां भवति आद्यताक्रमे प्रायोरिटी अतः किमपि कार्यं नास्ति अतः किं कुर्मः वेदांतं शृणुमः इति क्रमः न तु प्रायोरिटी एवं
चिन्तयन्तः यदि केऽपि सन्ति तर्हि तेषां कृते एव यमराजः वदति, मित्राणि, एतद् यत् वस्तु अस्ति आत्मविषयकं तत्तु श्रवणाय अपि न उपलभ्यते। महता भाग्येन यदि प्राप्तं चेदपि किं भवति तदग्रे वदिष्यति। अतः श्रवणाय अपि, श्रवणार्थमपि श्रोतुमपि यः न लभ्यः, यः इत्युक्ते यः आत्मा, एषः यः आत्मा, एतद् यत् आत्मज्ञानं न लभ्यते, श्रोतुमपि न लभ्यते, एषा विद्या न लभ्यते। अतः यः न लभ्यः, न लभ्यः तत्र यः इत्यस्य अर्थः अस्ति आत्मा। बहुभिः अनेकैः शृण्वन्तः अपि, बहवः अनेके शृण्वन्ति, शृण्वन्तः अपि, बहवः अनेके अन्ये यम आत्मानं न विद्युः, न विद्युः इत्युक्ते न विदन्ति। अर्थात बहवः शृण्वन्ति, बहवः शृण्वन्ति, परन्तु एतम् आत्मानं ते नावगच्छन्ति। अहं कः इति वास्तविकतया स्वस्य स्वरूपं नावगच्छन्ति। नावगच्छन्ति किमर्थम् इति, यतः पुनः संसारे एव तिष्ठन्ति। कदाचित् सम्यक् विवेचनं कर्तुं शक्नुवन्ति, यतः अन्ये तद्विषये तु न जानन्ति, तस्मात् यत् किमपि वदति तद् अन्येषाम् अपेक्षया विशिष्टमेव। अतः वक्तुः यदि वक्तृत्व शैली अस्ति, कला अस्ति, विवेचन सामर्थ्यमस्ति, तदा सः इतोपि उत्तमरीत्या वक्तुं शक्नोति। अहं तु तावदपि तथा बहु उत्तमरीत्या वक्तुं न शक्नोमि, परन्तु बहवः वक्तारः सन्ति, तेषां शैली तथा अस्ति, बहु रोचकतया ते वर्णयन्ति, कुर्वन्ति। परं यदि तेषां स्वस्य एव अवगमनं नास्ति, स्वयं अपि सम्यक्तया आत्मानं नावगतवन्तः, पुनः अनात्मनि स्थित्वा एव तेषां प्रवचनं व्यवहारः, एवं चेत् ये शृण्वन्ति, विद्यां प्राप्नुवन्तः सन्ति, ते ततः कथं तमात्मज्ञानं प्राप्नुयुः। यः स्वयं तावता विवेकेन विवेक्तुं न शक्नोति, विवेचनं कर्तुं न शक्नोति, तस्य तदेव कोटेड वाक्यम्, अनात्म कोटेड वाक्यं कथं अनात्मानं निष्कास्य आत्मानम् अवगच्छेयुः इति एतमर्थमेव सूचयितुं वदति। शृण्वन्तः अपि बहवः, बहवः अनेके शृण्वन्ति, तेषु अनेके अन्ये यम आत्मानं शृण्वन्ति ते अपि न विद्युः न विदन्ति। वयम् अवगन्तुं शक्नुमः श्रवणसमये कथं स्थितिः भवति, कथम् अवधानं भवति। एकः एव विषयः, एकमेव वाक्यम्, एकः एव वक्ता, एकस्मिन् काले, तथापि तस्मिन् समये बहवः श्रोतारः तदेकमपि वाक्यं ते अवगन्तुं न शक्नुवन्ति, अथवा भिन्नरीत्या अवगच्छन्ति। पूर्णतः अवगमनं कस्यचित् एव भवति। अन्ये किञ्चित् भिन्नम् अवगच्छन्ति, अन्ये किञ्चित् भिन्नम् अवगच्छन्ति, अन्ये किञ्चित् भिन्नम् अवगच्छन्ति, केचन न अवगच्छन्ति अपि। इति तत्र अवगमन सामर्थ्य भेदः तु सर्वेषाम् अस्ति, अस्माभिः अनुभूयते।
एवं चेत् सम्यक्तया ये अवगतवन्तः तादृशाः कति स्युः अत्र किं वदति ये अनेके बहवः शृण्वन्ति तेषु बहुषु अनेकेषु तम आत्मानं श्रुत्वा अपि शृण्वन्तः अपि श्रवणं कुर्वन्तः अपि न विद्युः न विदन्ति नावगच्छन्ति यथार्थतया इत्यर्थः किमर्थं नावगच्छन्ति भगवान् शंकराचार्यः तस्य कारणं वदति असंस्कृतात्मानः न विजानीयुः आत्मा तेषाम् अंतःकरणं मनबुद्धित्यादिकं कथमस्ति असंस्कृतमस्ति असंस्कृतमस्ति इत्युक्ते तस्मिन् आत्मनि अंतःकरणे रागद्वेषादीनां प्रभावः अस्ति रागाः द्वेषाः ईर्ष्या विषयप्राप्तिः लालसाः कामनाः एतत् सर्वं द्वेषरूपमस्ति अर्थात् तस्य अंतःकरणे एतेषां संस्कारः अस्ति एतेषां संस्कारः अस्ति भवतु वयं संस्कारः इति वदामः परन्तु संस्कारः नास्ति संस्कारः इत्युक्ते उत्तम क्रिया क्री धातोः प्रयोगः अस्ति संस्कारः सम्यक् कृतम् इति संस्कृतं तदेव संस्कारः संस्कारः इति उच्यते किमर्थं यतः तस्य प्रभावः अस्ति परन्तु सः संस्कारः वास्तविकतया द्वेषपूर्णः संस्कारः अस्ति अतः तत्र द्वेषाः इति कारणात् मालिन्यम् इति उच्यते अत्र किञ्चित् अवगन्तव्यं भवति यथा अस्माकं भित्तिः अस्ति वाल् तत्र वयं वर्णलेपनं कुर्मः खलु वर्णलेपनं कुर्मः इदानीं वर्णाः द्विधा भवितुमर्हन्ति एकं बहु सामान्याः एकं किञ्चित् उत्तमाः उत्तमः वर्णः अस्ति चेदपि तदपि केमिकल एव एकः पदार्थः एव कदाचित् तद्दृष्ट्या न तावान् उत्तमः तथापि तदपि पदार्थतया तु तदेव अस्ति एतस्य कृते किञ्चित् भिन्नरीत्या उदाहरणं पश्यामः प्राचीनकाले जनाः गृहेषु गोमयलेपनं कुर्वन्ति स्म गोमयः इत्युक्ते अथवा गोमयम् इत्युक्ते धेनूनां गवां मलमिति तदेव गोमयं गोबर यदुच्यते तेन लेपनं कुर्वन्ति स्म गृहेषु इदानीं सर्वेषां प्राणिनां यत् मलमस्ति तत् सर्वं लाक्षणिकतया गोबर इत्येव उच्यते धेनूनां यत् गोमयमस्ति तत् गोमयम् अन्य प्राणिनां यत् गोमयमस्ति तत् गोमयम् उभयमपि समानं नास्ति एकस्मिन् पावित्रमस्ति न दुर्गन्धः एकस्मिन् अपावित्रमस्ति दुर्गन्धाः सन्ति इति भेदः एवं एकः एव पदार्थः गोमयमिति परन्तु तस्मिन् पदार्थे तत्र एकत्र दोषः एकत्र शुद्धिः निर्दोषः एतद्द्वयमपि द्रष्टुं शक्यते एतद्द्वयं यद्यपि गोमयं यद्यपि निर्दोषदृष्ट्या अस्ति
तथापि यस्मिन् पदार्थे स्थाने एतस्य एतेषां वा लेपनं भवति तस्मिन् पदार्थे तस्य स्वरूपं तु गच्छति एव। अस्माकं वॉल मध्ये स्टैंडर्ड पेंटिंग कुर्मः अथवा सामान्यम् अल्पमूल्यस्यानि स्थापयामः, एतद्द्वयमपि यादृशमपि भवतु, अस्माकं वॉल अस्ति तस्य वास्तविकस्वरूपं तु गच्छति। अतः द्वयमपि तत्र दोषकारणम् इति भवति। रागः अपि दोषकारणम्, द्वेषः अपि दोषकारणम्। एतद्द्वयमपि मलम्। यस्मिन् अंतःकरणे रागः अस्ति सः विषयान् प्राप्तुमिच्छति, यस्मिन् अंतःकरणे द्वेषः अस्ति सः विषयाः लभ्यन्ते न वा इति विषयः नास्ति, परन्तु अन्यः किमर्थं प्राप्नोति, तेन न प्राप्तव्यम्। अहं न प्राप्नोमि चेत् चिन्ता मास्तु, परन्तु भवान् एषः अपि न प्राप्नोतु इति द्वेषः। द्वेषः अपि अस्ति। द्वेषः रागः एतद्द्वयमपि मलमेव अस्ति। अतः यस्मिन् अंतःकरणे रागद्वेषादीनां संस्काराः सन्ति तस्मिन् अंतःकरणे आत्मज्ञानस्य प्रवेशः भवितुं नार्हति। अतः वारं वारं वेदांत शास्त्रे आत्मनः शुद्ध्यर्थं भारपूर्वकम् उपदेशः क्रियते। आत्मशुद्धिं विना आत्मज्ञानं न संभवति। आत्मशुद्धि इत्युक्ते अंतःकरण शुद्धिः, हृदय शुद्धिः इत्युक्ते मनसः बुद्धेः इत्यर्थः। आत्मशुद्धि इति। आत्मशुद्धिं विना आत्मज्ञानं न भवति। आत्मज्ञानम् इत्युक्ते आत्मनः चैतन्य स्वरूपस्य बोधः न भवति इति द्वयोः मध्ये भेदः। एवं अत्र असंस्कृतात्मानः न विजानीयुः येषाम् अंतःकरणे एते विकाराः संभवन्ति। परिणामतः किं भवति, यदा वयं श्रवणं कुर्मः तस्मिन् समये यदि अंतःकरणे श्रोतुं सामर्थ्यमस्ति इत्युक्ते अंतःकरणं शुद्धमस्ति। शुद्धम् इत्युक्ते तस्मिन् अंतःकरणे रागद्वेषिणां प्रभावाः न वर्तन्ते। तदा अंतःकरण मात्रमेव यदा अस्ति तदा शुद्धमस्ति। स्वाभाविकतया सत्वगुणस्य कार्यमस्ति अंतःकरणम्। अतः तदानीम् अंतःकरणं शान्तं तिष्ठति। यदा शान्तं तिष्ठति तदा यत् किमपि श्रोत्राभ्यां श्रूयते तत्सर्वं गृह्यते। यदि अंतःकरणं शान्तं नास्ति तर्हि किमर्थं नास्ति? यतः तस्मिन् अंतःकरणे तदानीं विचाराः भवन्ति। उपनिषत् श्रवणं कुर्मः, मनः किमपि अन्यत् विचारयति। दिनस्य घटनां विचारयति। काः घटनाः अभवन् दिने? दिनस्य विचारः। अथवा केनचित् सह विवादः जातः, यद्यपि दिनस्य घटना एव, परन्तु बहवः घटनाः ताः न स्मर्यन्ते, विवादः स्मर्यते। एवं मनसि यदा घटनानां, विवादानां अथवा कामनाः उत्पन्नाः, इच्छाः सन्ति, किमपि करणीयमस्ति, तद्विषये शीघ्रं कक्षा समाप्तं भवतु, मया एतत् कार्यमस्ति, तद्विषये मध्यतः अहं कथं गच्छामि, इदानीं कक्षायाम् आगतः अस्मि, एवं कश्चनपि विचारः यदि अन्तःकरणे अस्ति तर्हि सः विचारः मार्गावरोधं करोति। यतः मनः कुत्र अस्ति तस्मिन् विचारे, बुद्धिः कुत्र अस्ति तस्मिन् विचारे,
अंतःकरणस्य वृत्तिः तदर्थमेव अस्ति। अतः अंतःकरणं प्रति प्रवेष्टुं द्वारमेव नास्ति। महान् सम्मर्दः अस्ति वृत्तीनां विचाराणां। कथं प्रविशति शुद्धविचारः, तदपि सात्विकः, किंचिदपि हिंसां न इच्छति, बलात् सर्वान् दूरे कृत्वा प्रवेष्टुं न शक्नोति। अतः तादृश असंस्कृतात्मनि एतेषां विचाराणां प्रवेशः भवितुं नार्हति। तस्मात् शृण्वन्तः अपि उपविश्य श्रवणं कुर्वन्ति चेदपि तेषां बुद्धौ एषः विचारः एतत् तत्त्वं न प्रविशति इत्यर्थः। एतदर्थमुक्तं शृण्वन्तोऽपि बहवो यं न विद्युः इति एकम् आत्मविद्यायाः विषये उक्तम्। एषा आत्मविद्या एतादृशी अस्ति यतः एताम् आत्मविद्यां सम्यक्तया ये जानन्ति, येषां सम्यक् बोधः अस्ति, तादृशाः वक्तारः न भवन्ति। सम्यक्तया ये जानन्ति इत्युक्ते श्रोत्रिय ब्रह्मनिष्ठाः। ये श्रोत्रियाः सन्ति अर्थात वेदं, वेदान्, वेदान्तान्, उपनिषदः एतत् सर्वं जानन्ति, सम्यक्तया जानन्ति, ते श्रोत्रियाः। ये तेषां जीवने वैदिक व्यवहारः अस्ति, उपनिषद ज्ञान पूर्वक व्यवहारः अस्ति। ते स्वात्मानम् अहं ब्रह्म इति भावयन्ति, तथा एव तेषां जीवनमस्ति। परपीडकाः न भवन्ति, अहिंसकाः ते इत्यादि सर्वगुण संपन्नाः, सर्वसत्वगुण संपन्नाः ते एतादृशाः श्रोत्रियाः। पुनः ब्रह्मनिष्ठाः अपि इति द्वितीयं विशेषणं। ब्रह्मणि नितरां तिष्ठन्ति इति ब्रह्मनिष्ठा। तेषां निष्ठा स्थितिः अर्थात कुत्र वर्तमानता कुत्र अस्ति, सदा सर्वदा स्वात्मनि एव तिष्ठन्ति, ब्रह्मणि एव तिष्ठन्ति। ते उच्यन्ते श्रोत्रिय ब्रह्मनिष्ठाः। एतादृशाः गुरवः न लभ्यन्ते। कदाचित् श्रोत्रियाः सन्ति, ब्रह्मनिष्ठाः भवेयुः, ब्रह्मनिष्ठावन्तः भवेयुः वा इति संशयः। ब्रह्मनिष्ठा वक्तुमपि न शक्यते, तादृशं किमपि लेबल् नास्ति। कोऽपि यथा कार्यालयस्य पुरतः स्वस्य उपाधिं सर्वं सूचयति। डॉक्टर अस्ति चेत् सम स्पेशलिस्ट इत्यादिकं किमपि किमपि कुतः। भारते तु तदेकं विशिष्य लिखन्ति, यूएसए अध्ययनं कृतं, यूके अध्ययनं कृतम् इति लिखन्ति चेत् किञ्चित् महत् वैशिष्ट्यम् इति केचन चिन्तयन्ति। तदपि ते कुत्र अध्ययनं कृतम् तदपि तेषाम् एकं पदमस्ति। तदा आश्चर्यमस्ति, किम् अधीतम् इति पदं भवितुमर्हति, कुत्र अधीतं तदपि पदमस्ति तेषाम्। एवम् एतदेवं नास्ति अहम् आत्मानं जानामि, कुत्र अधीतवान्, तत्र तत्र अधीतवान्, किम् अधीतवान्, आम् सर्वाः उपनिषदः अधीतवान् इत्यादि। एवं किमपि कोऽपि बोर्ड स्थापयति चेत् तेन किं फलकेन किमपि नास्ति, तस्मिन् अस्ति वा इति ज्ञातव्यं भवति। फलकं स्थापयित्वा उपविष्टः सः कुशलः वैद्यः एव इति वक्तुं न शक्यते। जनानाम् अभिप्रायेण ज्ञातुं शक्यते। अत्र तु किमस्ति, एतस्मिन् विषये जनानां केवलम् अभिप्रायमात्रं न पर्याप्तम्। सः मां कथम् आत्मज्ञानं बोधयति, तस्य बोधेन मयि आत्मज्ञानम् उत्पद्यते वा, अहं ब्रह्मास्मि मयि उत्पद्यते वा। यदि उत्पद्यते तर्हि तस्यां कक्षायां सः भवितुम् अर्हति। एवम् अत्र अस्ति एतस्य परीक्षणम्। अस्तु, परीक्षणस्य अत्र समयः नास्ति। अत्र तु यमराजः किं वदति, एषा आत्मविद्या तथा सुदुर्लभा अस्ति यतः एताम् आत्मविद्यां सर्वे न जानन्ति।
ये जानन्ति ते केचन विरलाः इव भवन्ति, विरलाः केचन ये सन्ति तान् वयं न जानीमः, अथवा तस्यां दिशि तान् अवगन्तुम् अस्माकं मनसि इच्छाः न सन्ति। एतस्मात् कारणात् तान् न प्राप्नुमः। तादृशाः विरलाः। अतः ये विद्युः जानीयुः श्रुत्वा तदर्थं तत् श्रावयितुम् अपि जनानां तस्य जनस्य अभावः अस्ति। एवम् आत्मविद्यायाः दुर्लभता उक्ता। इदानीम् आत्मविद्यायाः दुर्लभतायाः आधारेण एव अग्रे यदि कश्चन तादृशम् आचार्यं प्राप्नोति, शृणोति, सः तदा एव बुद्धः आत्मज्ञानी भवितुमर्हति, यदा तस्मिन् इतोपि एते केचन गुणाः सन्ति तदा एव। अतः तादृशस्य गुरोः दुर्लभतां, तादृशस्य शिष्यस्य अपि दुर्लभताम् अत्र सूचयति अग्रिम वाक्यद्वारा। आश्चर्यो वक्ता कुशलोस्य लब्धा, आश्चर्यो ज्ञाता कुशलोऽनुशिष्टः इति। अग्रे किंच अस्य वक्ता अपि, अस्य इत्युक्ते आत्मनः, अस्य आत्मनः आत्मज्ञानस्य वक्ता अपि आश्चर्यः। आश्चर्यः इत्युक्ते अद्भुतवदेव, अनेकेषु कश्चिदेव भवति। बहवः सन्ति, तेषु कश्चित् यदि एवमस्ति तर्हि सः अद्भुतवदस्ति। अर्थात् अद्भुतं यथा वयं जानीमः, बहवः वैद्याः सन्ति, चिकित्सकाः, तेषु कश्चन तादृशः अस्ति यस्य हस्तस्पर्शद्वारा रोगी स्वस्थः भवति, यस्य शल्यक्रिया निमित्तं सर्वे प्रतीक्षायां भवन्ति, विश्व प्रसिद्धः भवति। अतः कति चिकित्सकाः उत्तमम् अध्ययनं कृतवन्तः, तेषु कश्चन एकः यदि एतादृशः अस्ति तर्हि सः आश्चर्यवत् भवति। एवं बहवः ये अधीतवन्तः, पठितवन्तः, तेषु यदि कश्चित् आत्मबोधं कारयितुं समर्थः अस्ति तर्हि सः कीदृशः भवेत्? आश्चर्यवत्। अतः एतस्याः आत्मविद्यायाः प्रदाता यः आचार्यः अस्ति सः अपि यथा एते गुणाः ये तस्मिन् अपेक्षिताः तद्गुणवान् तद्गुणसम्पन्नः अस्ति चेत् आश्चर्यस्य विषयः अस्ति। अतः आश्चर्यः, आश्चर्यः इत्युक्ते अनेकेषु कश्चित् एव भवति इत्यर्थः, न तु सर्वसामान्यतया लभ्यन्ते। अस्तु, वक्ता लब्धः। इदानीं तम श्रुत्वा, अर्थात तथा श्रुत्वा अपि अस्य आत्मनः, आत्मनः इत्युक्ते आत्मज्ञानं श्रुत्वा, आत्मनः विषये श्रुत्वा, आत्मबोधं श्रुत्वा अपि कुशलः अर्थात निपुणः, सर्वे भवन्ति वा न, अनेकेषु कश्चिदेव लब्धा भवति। अर्थात आत्मज्ञानस्य लब्धा प्राप्तिकर्ता अपि कश्चिदेव भवति। बहवः शृण्वन्तः सन्ति, तेषु कश्चित् एव आत्मज्ञानम् अवगच्छति, प्राप्नोति इति। किमर्थम् एवं? यतः यः आचार्यः अस्ति सः दुर्लभः। वयं
एतस्मिन् युगे कलियुगे अपि तथा तु द्रष्टुं न शक्नुमः। बहवः आचार्याः सन्ति, ऑनलाइन अपि लभ्यन्ते, दुर्लभः कुत्र? अहं तु दुर्लभः इति न पश्यामि इति बहूनां कथनमस्ति खलु। अर्थात् उपनिषत् पाठयितारः, ब्रह्मसूत्र पाठयितारः, उपदेशकाः, योगसूत्र पाठयितारः, योगवर्गचालयितारः, ते तादृशबोधकाः, अध्यापकाः, शिक्षकाः, आचार्याः, विद्वांसः बहवः सन्ति। तेषां पैकेज अपि अस्ति। एतावत्सु दिनेषु कुण्डलिनी जागरणं कारयिष्यामि इति करिष्यामि इति तादृशाः अपि सन्ति। निश्चयेन ईश्वर प्राप्ति भगवत प्राप्ति भविष्यति। तदर्थं यथा विवेकानन्दः रामकृष्णं प्रति प्रश्नं कृतवान्, किं भवान् ईश्वरं दृष्टवान् वा इति। रामकृष्णः वदति, आम् अहं दृष्टवान् अस्मि, भवते अपि दर्शयितुं शक्नोमि। तथा कोऽपि अस्मान् यदि प्रश्नं पृच्छति, भवान् ईश्वरं दृष्टवान् वा, तदेव वाक्यं वदामः, आम् अहं दृष्टवान् अस्मि, भवतेपि दर्शयितुं शक्नोमि। एवं वक्तारः सन्ति। किमर्थम्? उपनिषद अध्ययनं कृतमस्ति। उपनिषत्सु आत्मा इति उच्यते, ईश्वरः इति उच्यते। तत्पठितं, तत्पठितं तदनु जीवितं वा? अतः उच्यते न केवलं श्रोत्रियत्वं पर्याप्तं, श्रोत्रियाः ब्रह्मनिष्ठाः अपि ब्रह्मनिष्ठावन्तः अपि भवेयुः। श्रोत्रियः श्रोत्रिय ब्रह्मनिष्ठः इति उच्यते। श्रोत्रियश्च ब्रह्मनिष्ठश्च तादृशः। तदर्थं तस्य एषा परिकल्पना अस्ति, परिसीमा अस्ति, क्राइटेरिया अस्ति। एवं सः तादृशः एतादृशः आवश्यकः इति। अतः किमस्ति अत्र? श्रुत्वा अपि अस्य आत्मनः विषये बहवः शृण्वन्ति, परन्तु तेषु कश्चन कुशलः। कुशलः इत्युक्ते कुशल शब्दस्य अर्थः कुशं लाति इति कुशलः। प्राचीन काले गुरुकुलेषु छात्राः भवन्ति स्म। ते छात्राः प्रातः उत्थाय संध्यावन्दनादिकं पूजादिकं सर्वं कुर्वन्ति स्म। संध्यावन्दनादि निमित्तं पूजा निमित्तं कुशः इति एकं तृणं, तत् तृणम् आवश्यकं भवति। मुञ्जा इति उच्यते, कुशः मुञ्जा। अतः मुञ्जा मुञ्जा तृणमानीय तेन आसन निर्माणम्। अत्र वयं तल्पं स्वीकुर्मः, ते मुञ्जा तल्प निर्माणं कुर्वन्ति। न श्रूयते विवेक जी। आं महोदय।
श्रूयते। आम्। कुशलः इति पदस्य विवेचनं प्रचलति स्म। अहं भवतः पुरतः अस्मि इति चिन्तनीयं, यतः कदाचित् चित्रं न स्यात्, आगच्छेत् वा। आगतम्। कुशलः इति पदस्य कुशलः इति पदस्य विवेचनं प्रचलति स्म। कुशं लाति इति कुशलः। कुशः इति एकं तृणं मुञ्जा इति उच्यते। अतः ब्रह्मचर्यावस्थायां, न केवलं ब्रह्मचर्यावस्थायां, गुरुकुलेषु आचार्याः अपि तथैव जीवनं कुर्वन्ति स्म। तेषां शय्या, तेषाम् आसनं, तेषां यज्ञोपवीतं तत्र तस्मिन् स्थाने मुञ्जा, तथैव कटिप्रदेशे अपि मुञ्जाबन्धनं कुर्वन्ति स्म। एवं मुञ्जायाः उपयोगः। मुञ्जायाः वैशिष्ट्यं किमस्ति? कुशस्य वैशिष्ट्यं किम् इत्युक्ते, कुशं छेत्तुं, निष्कासयितुं यदि गच्छति तर्हि यथा ब्लेड तीक्ष्णता भवति, क्षुरपत्रं यथा तीक्ष्णं भवति, तीक्ष्णता, तथैव तीक्ष्णता तेषां पत्राणां भवति। अतः यदि अंगुलिः विपरीतं किंचित् अपि गच्छति चेत् कर्तनं भवति। अतः तृणं यथा ऊर्ध्वम् अस्ति तदनुसारमेव हस्तः यदि गच्छति तर्हि हस्तः रक्षितः भवति। प्रायः तृण उत्पाटनार्थं बालाः यदा गच्छन्ति तर्हि बहु प्रयत्नपूर्वकम् आनयन्ति चेदपि किंचित् कुत्रचित् तु कर्तनं भवत्येव, हस्तयोः पादयोः शरीरस्य वा। अतः किंचित् अपि व्रणम् अप्राप्य यः कश्चन आनयति सः कुशलः इति उच्यते स्म। इदानीम् एवं कुशल शब्दस्य व्याख्या, एषः अर्थः सर्वक्षेत्रेषु, अर्थात् यत्र कुत्रापि गच्छति तत्र सः शुद्धतया यदि तिष्ठति, तस्मात् प्रभावात् रहितः यदि भवति। उदाहरणं यथा ये मद्यपाः सन्ति तेषु अपि यदि सः वासं करोति, स्वयं मद्यं न पिबति चेत् सः अन्येषाम् अपेक्षया कुशलः इति उच्यते। विद्याग्रहणाय ये विद्यार्थिनः छात्राः गच्छन्ति ते छात्राः, सर्वेषां छात्राणां मध्ये अन्ये छात्राः केचन बहिर्मुखाः भवन्ति। अतः छात्रजीवने चलच्चित्रं द्रष्टुम्, अटनार्थं गन्तुं, तत्कर्तुं बहवः उन्मुखाः भवन्ति। केचन तादृक् भवन्ति, तादृशाः भवन्ति येषां तादृशविषयेषु रुचिः न भवति, केवलम् अध्ययनं कुर्वन्ति सम्यक्तया। अतः तादृशाः ते तस्मिन् वातावरणे मित्रमण्डल्यां मित्रेषु स्थित्वा अपि तत्प्राप्तुं तथा अवधानपूर्वकं जीवन्ति चेत् सः कुशलः इति उच्यते। ते कुशलाः इति सर्वक्षेत्रेषु। एवं आत्मज्ञानप्राप्तौ अपि एतस्मिन् क्षेत्रे एवं विधः यः अस्ति सः कुशलः इति उच्यते। अतः निपुणः, तस्य व्याख्या कुशल शब्दस्य दत्ता निपुणः। श्रुत्वा अपि अस्य आत्मनः विषये आत्मज्ञानं श्रुत्वा अपि कुशलः कश्चन निपुणः, कुशलेन निपुणेन आचार्येण अनुशिष्टः सन्, अर्थात सः छात्रः अनुशिष्टः अस्ति, अनुशासन संपन्नः। कस्य अनुशासनं प्राप्तवान् अस्ति? गुरोः अनुशासनं प्राप्तवान् अस्ति। गुरुः यः अनुशासनं कृतवान् अस्ति, येन एषः शिष्यः अनुशिष्टः, सः गुरुः अपि कीदृशः? सोऽपि कुशलः, सोऽपि अनुशिष्टः। अतः कुशलेन निपुणेन
आचार्येण अनुशिष्टः एषः शिष्यः निश्चयेन कुशलः भवति। अतः शिष्याणां परिचयः गुरोः नाम्ना तथैव गुरोः अपि परिचयः शिष्याणां नाम्नः भवति। शिष्यः गुरोः अपेक्षया अपि अधिकतरं यदि ज्ञानं प्रददाति प्रयच्छति व्यवहारकुशलः तर्हि अहो एतस् गुरुः अपि अभिमान अहो सः मम शिष्यः गुरोः अपि अभिमानं भवति। तथैव गुरुः यथा प्रसिद्धः अस्ति तस्य कश्चन शिष्यः यदि एवं ज्ञानी अस्ति अवबोधयति तर्हि अहो गुरुः स्वयं तादृशः तर्हि शिष्यः अपि भवेदेव इति उच्यते। कुशलेन आचार्येण निपुणेन आचार्येण अनुशिष्टः कश्चन ज्ञाता भवति। अर्थात आचार्यः स्वयं श्रोत्रिय ब्रह्मनिष्ठः अस्ति, कुशलः अस्ति, ज्ञाता अस्ति। अतः सः स्वस्य यत् ज्ञानमस्ति तत् परिपूर्णतः स्वशिष्यं प्रति अपि दातुं शक्नोति, समर्थः अस्ति। तस्मात् तच्छ्रुत्वा शिष्यः अपि समर्थः भवति, सोऽपि आत्मज्ञानी भवति, अवगतिं ज्ञानं प्राप्नोति। अतः एतदर्थं किमुच्यते? श्रुत्वा अपि आत्मनः कुशलः निपुणः अनेकेषु लब्धः यः कश्चिदेव भवति। अर्थात कश्चन एव आत्मज्ञानं प्राप्नोति। किमर्थं? यस्मात् आचार्यः ज्ञाता कश्चिदेव, कश्चिदेव तादृशः आचार्यः ज्ञाता भवति। सः आचार्यः तस्य आचार्यस्य समीपम् उपविश्य यः ज्ञानं प्राप्नोति, आचार्यस्य निर्देशनं प्राप्य यः जीवनं यापयति, यस्य जीवनं विवेकपूर्वकमस्ति, तादृशः यः शिष्यः इत्युक्ते तस्य अंतःकरणं शुद्धमस्ति, तस्मिन् रागद्वेषयोः प्रवेशः नास्ति। तादृश शुद्धान्तःकरणः सः शिष्यः कुशलेन आचार्येण अनुशिष्टः सः शिष्यः निश्चयेन आत्मबोधं प्राप्नोति। अतः सः आत्मबोधं यः प्राप्नोति तदपि किमस्ति? आश्चर्यम्। इत्युक्ते एतावन्तः आचार्याः सन्ति, तेषु यदि कश्चन तादृशः आचार्यः आश्चर्यम्। बहवः शिष्याः सन्ति, तेषु कश्चन तादृशः शिष्यः आश्चर्यम्। इत्युक्ते एषा विद्या, एतत् ज्ञानमेव तादृशमस्ति। एतत् प्राप्तुं यदि प्रयत्नं करोति तदपि महदाश्चर्यं। यतः जनाः तु केवलं कामनानिमित्तं प्रयासं कुर्वन्ति, केवलम् इच्छापूर्त्यर्थं कर्माणि कुर्वन्ति। तेषु यदि कश्चन एतत् सर्वं सुखं वैभवं त्यक्त्वा भिन्नमार्गम् अध्यात्ममार्गं प्राप्नोति तदा आश्चर्यवत् भवति। तेषु बहवः ये सन्ति, यदि कश्चन तादृशं गुरुं प्राप्नोति, यतः शिष्याः एव न सन्ति चेत् गुरवः कुत्र? गुरवः अपि आदौ शिष्याः भवन्ति। अतः शिष्याः सन्ति चेत् ततः कश्चन गुरुः भवति। पुनः गुरुः अस्ति, यदि ग्रहीतारः शिष्याः न सन्ति चेत् किम्? अतः पुनः शिष्याः सन्ति चेत् गुरुः किमपि दातुं शक्नोति। गुरुः किमपि ददाति, शिष्याः गृह्णन्ति, तेषु कश्चन एव योग्यतया यथार्थतया गृह्णाति। यदि कश्चन यथार्थतया गृह्णाति तर्हि तस्य पृष्ठतः गुरोः शिष्यस्य उभयोः अपि परिश्रमः भवति। गुरुः अपि तथा आत्मवित् ब्रह्मविद् अस्ति, ब्रह्मविद् आपनोति परम् इति मंत्रः अस्ति। अतः परं तत्त्वं परमात्म तत्त्वं सः प्राप्नोति। सः एव ब्रह्मवित् ब्रह्मोपदेशं कर्तुं समर्थः भवति, सः ब्रह्मोपदेशं करोति। एवं चेत्
बहुषु यः कश्चन सम्यक्तया अंतः शुद्धतया गृह्णाति सः पुनः यथा गुरुः ब्रह्मविदस्ति तथा सः अपि ब्रह्मविद् भवत्येव न अत्र संदेहः इति अत्र विद्यायाः एषा या विद्या यस्य समीपे अस्ति तस्य गुरोः समीपतः तस्मात् गुरोः ये विद्यां गृह्णन्ति तादृशाः दुर्लभाः शिष्याः इति एतत् सर्वमपि दुर्लभमस्ति सामान्यतः एतत् पठितुं जनाः न भविष्यन्ति यूनिवर्सिटीस् मध्ये बहवः विभागाः सन्ति केषुचित् विभागेषु बहु छात्राः भवन्ति केषुचित् विभागेषु केचनैव भवन्ति तस्य कारणं किम् सरलं किम् इति प्राप्तुं गच्छन्ति आत्मविद्या तथा सरलं नास्ति द्वितीयं कारणं किम् प्राप्य उद्योगं प्राप्तुं विद्यां प्राप्य उद्योगं प्राप्तुं चिन्तयन्ति आत्मविद्या उद्योगमपि न ददाति एवं एकैकम् अंशं पश्यामः चेत् आत्मविद्या अन्य विद्यानाम् अपेक्षया इत्युक्ते सांसारिक विद्यानाम् अपेक्षया सांसारिक विद्या संसारं प्रति वैभवं प्रति नयन्ति आत्मविद्या संसारं त्याजयति वैभवं त्याजयति सर्वं त्यक्त्वा अर्थात सुखं त्यक्त्वा दुःखपूर्णं जीवनं कः इच्छेत् यदि कश्चन इच्छति चेत् दुर्लभः आश्चर्यमेव तादृशः कश्चन सर्वं त्यक्त्वा एतत् सर्वं सूचयितुमेव अत्र आत्मनः दुर्लभता आत्मज्ञानस्य दुर्लभता तादृश आचार्यस्य दुर्लभता तादृश शिष्यस्यपि दुर्लभता इति सूचयति एतत् सूचयित्वा इनडायरेक्टली नचिकेतसं वदति भवान् तु न तादृशः त्वादृगन्यः शिष्यः एवं मया न दृष्टः इति एतादृशः त्वम् एवं नचिकेतसं प्रति सूचयित्वा अस्माकं सर्वेषां कृते एषः उपदेशः अस्ति आत्मविद्या प्राप्त्यर्थं कृपया कटिबद्धाः भवन्तु सन्नद्धाः भवन्तु एतदस्ति चेत् एवं प्राप्तुं शक्यं भवति अन्यथा एषा विद्या न लभ्यते इति अस्माकं सर्वेषां कृते सावधानाः भवन्तु इति सूचना अस्ति यमराजस्य ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्री गुरुभ्यो नमः हरिः ॐ नमस्ते शांत जी। ॐ धन्यवाद स्वामी जी। धन्यवादः स्वामीजी। नमस्ते महोदय। नमस्ते मम संशयः वर्तते। अस्तु, अत्र श्रोत्रियब्रह्मनिष्ठा इति उक्तं भवता, तत्र भवान् अस्ति वा? अस्तु, अस्तु। श्रोत्रियब्रह्मनिष्ठा इति उक्तं किल? तत्र श्रोत्रं श्रुतम् इति किमर्थं तत्र प्राधान्यं दत्तं? पठितं वा अथवा अन्यरीत्या वा न भवति? श्रोत्रियब्रह्मनिष्ठा इति दत्तमस्ति, तस्य प्राधान्यं किं, मुख्यत्वं किं तत्र भवति? वेदानाम् एकम् अपरमपि नाम अस्ति श्रुतिः। श्रुतिः इति वेदाः, वेदः, वेदमन्त्रः। एतस्य वेदस्य अथवा एतेषां वेदानां कोऽपि कर्ता नास्ति।
भगवान् वेदव्यासः अपि मन्त्राणां व्यवस्थितीकरणं कृतवान्। इत्युक्ते मन्त्राः आसन्, तान् मन्त्रान् एकत्रितान् कृत्वा अयं ऋग्वेदमन्त्राः मन्त्रः अर्थात् एते ऋग्वेदमन्त्राः अयं ऋग्वेदः, एते यजुस्मन्त्राः अयं यजुर्वेदः, एते साममन्त्राः गीतिरूपाः अयं सामवेदः, एते अथर्वमन्त्राः अतः अयम् अथर्ववेदः इति वेदानां वर्गीकरणं कृतवान्। वेदाः तु आसन् एव, परन्तु मन्त्राणां वर्गीकरणं कृत्वा एते मन्त्राः कस्य वेदस्य इति निर्धारणम्। अन्यथा ते वेदत्रयी इति उच्यन्ते स्म। अस्तु इति एकः अंशः। इत्युक्ते वेदव्यासः अपि वेदानां कर्ता नास्ति इति स्पष्टम्। सामान्यतः वस्तु अस्ति चेत् कर्ता भवति। वेदानां कर्ता कः? वेदानां कर्ता ईश्वरः एव अस्ति। अतः अस्माकं सर्वेषां कृते वेदः तु ईश्वरप्रदत्तः इति। सृष्टिरचनाकाले एव सृष्टेः ज्ञानं, पुनः सृष्टिः संसारः इति बन्धनमस्ति, तस्मात् बन्धनात् मोक्षार्थं मुक्तिं प्राप्तुं ज्ञानं यत् स्थापितं भगवता तदेव अस्ति वेदज्ञानम्। अतः जगद्विषयकं ज्ञानं, जगत्प्राप्त्यर्थं ज्ञानं, जगतः निवृत्त्यर्थमपि ज्ञानम्, उभयमपि ज्ञानम् अत्र भगवता स्थापितमस्ति। अतः कर्म, उपासना, ज्ञानम् इति एतत्त्रयमपि अस्ति। एतत्त्रयं श्रुतिपरम्परया प्राप्यते। इत्युक्ते ये ऋषयः मन्त्रान् उपासना समये, ध्यान समये अथवा मन्त्रान्वेषण समये श्रुतवन्तः, अतः श्रुत्वा एव एतान् मन्त्रान् प्राप्तवन्तः। तदर्थम् उच्यते श्रुति परंपरया प्राप्ताः मंत्राः। पुनः ते अपि श्रुत्वा मंत्रान् प्राप्तवन्तः, ते पुनः श्रावितवन्तः। अतः अन्ये तेषां शिष्याः तान् मंत्रान् प्राप्तवन्तः। प्राचीन कालस्य एषा परंपरा आबहोः कालात् इदानीमपि अस्ति। इदानीं ते मंत्राः अक्षर रूपेण अपि प्राप्यन्ते इति अन्यः विषयः। परन्तु अक्षर रूपेण प्राप्य अपि आचार्यः कश्चन मंत्रान् पाठयति चेतेव सस्वरं सः पठितुं शक्नोति। अन्यथा सस्वरहीन मंत्राः अप्रभावशालिनः भवन्ति। तस्मात् सस्वरम् अध्येतुं गच्छन्ति। अतः स्वर अध्ययनं, सस्वरं मंत्र प्राप्तुं पुनः इदानीमपि श्रवण परंपरा एव अस्ति। अतः श्रुति परंपरया, श्रवण परंपरया प्राप्यते। तस्मात् वेदानाम् अपरं नाम अस्ति श्रुतिः। श्रुति द्वारा एव स्मृतिः। इत्युक्ते ये ऋषयः तेषां वेदानाम् आधारेण तदेव भिन्न भिन्न रूपेण बोधं ज्ञानं जनानां कृते एकत्रीकृत्य ग्रंथरूपेण प्रकाशितवन्तः। अतः ते ग्रन्थाः स्मृति ग्रन्थाः। श्रुति स्मृति पुराणाः, श्रुति स्मृति पुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शंकरं लोकशंकरम्। श्रुति श्रुतयः स्मृतयः पुराणानि इति परंपरा अस्ति। अतः श्रुतिः तदर्थम् उच्यते। श्रुति संपन्ना यः अस्ति सः श्रोत्रियः। अस्तु महोदय, धन्यवादः। अन्यनिवेदनमस्ति। इदानीं सांसारिककार्यमस्ति। सोमवासरे भवान् पूर्वम् उक्तवान्
वर्गारम्भे, किन्तु तत्र गन्तव्यमस्ति मया, अतः वर्गागमनं न शक्यं, क्षम्यतां। अस्तु, सोमवासरे मम तु क्षमा सदा सर्वदा अस्ति, परन्तु भवती न गच्छति चेदपि तत् कार्यं सम्पत्स्यते। सत्यमेव, किन्तु निकटबन्धु इत्युक्ते मम सहोदर्याः। त्रिवारं चिन्तयतु। अहं न गमिष्यामि चेत् कार्यं न भविष्यति वा, अहं न गमिष्यामि चेत् कार्यं न भविष्यति वा, अहं न गमिष्यामि चेत् कार्यं न भविष्यति वा, तदा भवती एव वदिष्यति भविष्यति, कार्यं तु भविष्यति। भवती तत्तु गच्छतु। सत्यम्। जगति बान्धत्वे अस्ति। बान्धत्वे क्लेशः भविष्यति, कार्यं भविष्यति एव। मम क्लेशः अपि सहोदर्याः अस्माकं मनसि क्लेशः भवति, न गतवन्तः इति किमिति भवतु। क्षम्यतां महोदय। मम सहोदर्याः पुत्र्याः सीमन्तमुहूर्तमस्ति, बहु कालात् अनन्तरम् आगतम्, इदानीं विवाह अनन्तरं बहु वर्षेभ्यः अनन्तरम् आगतम् इति, तदर्थमेव गन्तव्यम् इति अस्ति। सत्यमस्ति, आम्। मम जीवने एवं बहुवारम् अभवत्। ओ, गृहे ममापि परिवारः पूर्वाश्रमस्य, सर्वेषां विवाहः अभवत्, तेषां जन्मपि अभवत्, ते सर्वे आहूतवन्तः। भवता विना कार्यं न भविष्यति इत्यपि उक्तवन्तः, परन्तु सर्वम् अभवत्। इदानीमपि भवति। इदानीमपि गत दिनत्रयात् पूर्वमेव मम ज्येष्ठभ्रातुः पुत्र्याः ब्रेन् ट्यूमर् आसीत्, तस्याः ऑपरेशन् अभवत्। डॉक्टर् सर्वम् अहं सूचितवान् अत्र उपविश्य, सर्वम् अभवत्, सम्यक् अभवत्, परन्तु मम उपस्थितिं विना अपि सर्वम् अभवत्। भवितुं शक्यते, सर्वं प्रचलति, एवमेव अस्ति जगत्। वयं चिन्तयामः अस्माकं सत्यम्। अहं न भवामि चेत् किं भविष्यति, जगत् भविष्यति, सूर्योदयः भविष्यति। अस्तु, प्रश्नः सः नास्ति, प्रश्नः अस्ति अस्माकम् अन्तः शुद्धिः भवतु। एते सर्वेपि एतानि विघ्नानि सन्ति, अतः एतद् विघ्नरूपेण दृष्ट्वा तत्र गच्छति चेतपि, एतद् विघ्नरूपेण पश्यति चेतपि तस्मिन् आत्मलिप्तिः न भवति। आत्मलेपः यदि नास्ति तर्हि आत्मनः शुद्धिः यदा भवति तदा यत्र उपस्थितः भवामः तत्रापि शुभं भवति। एतादृशस्य जनस्य समाजे प्रसंगे कुत्रचित् उपस्थितिः अपि शुभकरी भवति। यस्य हृदयं शुद्धमस्ति सः यत्र तिष्ठति तत्रस्थ वातावरणं शुद्धं करोति। एवम् अस्माभिः चिन्तनीयं, प्राप्तव्यं। तदेव अस्ति सज्जीवनं, साधुजीवनं, सन्तजीवनं। हिमालयम् आगत्य वासं करोति तस्मात् एव साधुरिति न उच्यते। काषायवस्त्रं गृह्णाति चेत्, धरति चेतेव साधु इति न उच्यते। साधुता तु अस्माकं हृदये, अस्माकं मनसि, अस्माकं बुद्धौ अपेक्षते, तत् आवश्यकम्। अहं सर्वदा सर्वान् वदामि। अतः केचन वदति अहं शिष्यः भवितुम् इच्छामि, अहं वदामि अहं शिष्यनिर्माणं न करोमि एव। मम मन्त्रदीक्षा नास्ति। इच्छन्ति चेत् बहवः गुरवः सन्ति, अहं सूचयामि तत्र गत्वा दीक्षां स्वीकरोतु, गुरवः सन्ति भविष्यन्ति। अहं तु एवमेव अस्मि। एतदर्थं यतः अस्माकं केवलम् अन्तः शुद्धिः अस्ति, अतः कर्मसु यदा गच्छामः तदा शुद्धान्तःकरणेन यदि उपस्थितिः अस्ति तर्हि तादृशकर्माणि अपि शुभानि भवन्ति इति भावनीयं। गन्तव्यं, न गन्तव्यम् इति नास्ति, गन्तव्यं, परन्तु तत्र तेषु अहमस्मि चेत् एव भविष्यति इति न। ईश्वरः अस्ति सर्वदा। ईश्वरः इदानीं समयं दत्तवान् अस्ति, अहमपि अस्मि उपाधिना सह, अतः सोपाधिकम् अहमपि तत्र गच्छामि, भवामि, सर्वेषां शुभं भवतु इति भावः प्रयतः। एवं गन्तव्यं, तथा गच्छतु, गच्छतु, परन्तु तथा गच्छतु। धन्यवादः महोदय। चिन्तने व्यवहारे तु परिवर्तनम् आगतमेव। इदानीम् एतादृश वेदान्तवर्गाः, अनन्तरम् अन्य पाठनं,
योगाभ्यासं सर्वमपि कृत्वा कृत्वा किञ्चित् परिवर्तनम् आगतम् एव मनसि शान्ततया तादृशरीत्या यथा भवान् इदानीम् उक्तवान् तादृशरीत्या अस्माकं मनः अपि शुद्धता भवतु अस्माकं परिसरः अपि पासिटिव् वैब्रेशन् तादृशमेव भवतु इति रीत्या चिन्तनम् आगतमेव तदर्थं धन्यवादः सम्यक् तर्हि शुभं भवतु सर्वेषां पुनर्मिलामः धन्यवादः स्वामी। धन्यवादः प्रणाम स्वामी जी। धन्यवादः स्वामी। ओम प्रणाम स्वामी। धन्यवादः।